श्री राधा कृष्ण चरण कमलेभ्यो नमः। श्रीमद्भगवत गीता। ओम श्री परमात्मने नमः। गीता गंगा गायत्री सीता सत्या सरस्वती ब्रह्म विद्या ब्रह्मवल्ली त्रिसंध्या मुक्त गेहने अर्धमात्रा चिदानंदा भवानी भ्रांतिनाशिनी वेदत्रये पानंता तत्वार्थ ज्ञान मंजरे। ओम शांताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगविद्यानगम्यं वंदे विष्णुं भवभयहरं सर्वलोकैकनाथं। यं ब्रह्मा वरुणेन्दु रुद्रमरुताय स्तुवन्ति दिव्यैस्तवैर्वेदैः साङ्गपदक्रमोपनिषदैर्गायन्तीं सामगाः। ध्यानावस्थे तद्गतेन मनसा पश्यन्त यं योगिनो यस्यां तं न विदुः सुरासुरगणा देवाय तस्मै नमः। वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुम्। ओम श्री परमात्मने नमः। अथ सप्तमोऽध्यायः। श्रीभगवानुवाच मय्यासक्तमनः पार्थ योगमयुजन्मदाश्रया असंशयं समग्रं मां यथा ज्ञास्यसि तच्छृणु। ज्ञानं तेऽहं सविज्ञानमिदमवक्ष्याम्यशेषतः यज्ञात्वा नेहूयोऽन्यज्ञ ज्ञातव्यमवशिष्यते। मनुष्याणां सहस्रेषु कश्चित् तत्सिद्धये यततामपि सिद्धानां कश्चिन् मां वेत्ति तत्त्वतः। भूमिरापो नलो वायुः खं मनो बुद्धिरेव च अहङ्कारी यतियं मे भिन्ना प्रकृतिरष्टधा अपरेयमितस्त्वन्वां प्रकृतिं विद्धि मे पराम्। जीवभूतां महाबाहो येदं धारयते जगत् एतद्योनीनि भूतानि सर्वाणीत्युपधारय। अहं कृष्णस्य जगतः प्रभवा प्रलयस्तथा मत्तः परतरं नान्यत् किञ्चिदस्ति धनञ्जय। मयि सर्वमिदं प्रोतं सूत्रे मणिगणा इव रसोऽहमप्सु कौन्तेय प्रभास्मि शशिशूरयो। प्रणवा सर्ववेदेषु शब्दाख्ये पौरुषं नृषु पुण्यो गन्धा पृथिव्यां च तेजश्चास्मि विभावशौ। जीवनं सर्वभूतेषु तपश्चास्मि तपस्विषु। बीजं मां सर्वभूतानां विद्धि पार्थ सनातनं। बुद्धिर्बुद्धिमतामस्मि तेजस्तेजस्विनामहम्। बलं बलवतां चाहं कामरागविवर्जितं। धर्मविरुद्धो भूतेषु कामोऽस्मि भरतर्षभ। ये चैव सात्विका भावा राजसास्तामसाश्चये मत्तेवेति तान् विद्य न त्वं तेषु ते मयि। तिर्भिर्गुणमयैर्भावैः रेभिः सर्वमिदं जगत् मोहितं नाभिजानाति मामेव्यया परमव्ययम्। दैवी हि एषा गुणमयी मम माया दुरतया मामेव ये प्रपद्यन्ते मायामेतामुतरन्ति ते। न माम दुष्कृतनो मूढा प्रपद्यन्ते नराधमा माययापहृत जाना आसुरं भावमाश्रितः। चतुर्विधा भजन्ते मां जना सुकृतिनो अर्जुन। आर्तो जिज्ञासुरर्थार्थे ज्ञानी च भरतर्षभ। तेषां ज्ञानी नित्ययुक्त एक भक्तिर्विशेष्यते। प्रियो हि ज्ञानिनोत्यर्थमहं स च मम प्रियः। उदारा सर्व एवैते ज्ञानी त्वात्मैव मे मतम्। आये स्थिता सहि युक्तात्मा मामेवान्तुमां गतिम्। वहूनां जन्म नामन्ते ज्ञानवान् मां प्रपद्यते। वासुदेवः सर्वमिति स महात्मा सुदुर्लभः
कामयितैः ज्ञाना प्रपद्यन्ते देवता तं तं नियमास्थाय प्रकृत्या नियता स्वय यो यो यां यां तनुं भक्तः श्रद्धया रचितुमिच्छते तस्य तस्याचलां श्रद्धां तामेव विदधामहम् सा तया श्रद्धया युक्तस्तस्याराधनमीहते लभते च तथा कामान् महेव विहितान्वितान् अन्तवतु फलं तेषां तद्भवत्यल्पमेधसां देवान् देवयजो यान्ति मद्भक्ता यान्ति मामपि अव्यक्तं व्यक्तिमापन्नं मन्यन्ते मां बुद्धया परमभावं जानन्तो ममाभयमनुत्तमम् नाहं प्रकाशा सर्वस्य योगमाया समावृता मूढोऽयं न विजानाति लोको मामजमव्ययम् वेदाहं शमतीतानि वर्तमानानि चार्जुन भविष्याणि च भूतानि मां तु वेद न कश्चन इच्छा द्वेष समुत्थेन द्वन्द्वमोहेन भारत सर्वभूतानि सम्मोहं सर्गे यान्ति परन्तप येषां त्वन्तगतं पापं जनानां पुण्यकर्मणां ते द्वन्द्वमोहनिर्मुक्ता भजन्ते मां दृढव्रता जरामरणमोक्षाय मामाश्रित्य यतन्ते ते ब्रह्म तद्विदुः कृष्ण मध्यात्मं करं चाखिलम् साधिभूताधिदैवं मां साधियज्ञं च ये विदुः प्रयाणकाले अपि च मां ते विदुर्युक्तः चेतसः। ओम तत्सत् श्रीमद्भगवद्गीतासु उपनिषद् ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे ज्ञान विज्ञान योगो नाम सप्तमो अध्यायः। हरि ओम तत्सत् हरि ओम तत्सत् हरि ओम तत्सतः। ओम श्री परमात्मने नमः। अथाष्टमोऽध्यायः। अर्जुन उवाच किम तद ब्रह्म किमध्यात्मं किम कर्म पुरुषोत्तम अधिभूतं च किं प्रोक्त मधिदैवं किमुच्यते अधियज्ञा कथं कोऽत्र देहेऽस्मिन् मधुसूदन प्रयाणकाले च कथं जियोऽस्नितात्मभिः। श्रीभगवानुवाच अक्षरं ब्रह्म परमं स्वभावोऽध्यात्ममुच्यते भूतभावोद्भव करो विसर्गा कर्म संजिता अधिभूतं क्षरो भावः पुरुषश्चाधिदैवतम् अधियज्ञोऽहमेवात्र देवृताम्बर अन्तकाले च मामेव स्मरन्मुक्त्वा कलेवरं या प्रयाति समद्भावं याति नास्त्यत्र संशय यं यं वापि स्मरन्भावं त्यजन्त्यन्ते कलेवरं तं तमैवेति कौन्तेय सदा तद्भावभावितः। तस्मात् सर्वेषु कालेषु मामनुस्मरयुध्य च मयि अर्पितमनोबुद्धिर्मामेवैष्य संशयम् अभ्यासयोगयुक्तेन चेतसा नान्यगामिनः परमं पुरुषं दिव्यं याति पार्थानुचिन्तयन् कविं पुराणमनुशासितार मनोरणीयां समंस्य मृद्या चर्वस्य धातारमचिन्तरूप मादित्यवर्णं तमसा परस्तात् प्रयाणकाले मनसा चलेन भक्त्या युक्तो योगबलेन चैव भ्रवोर्मध्ये प्राणमावेश्य सम्यक् शतं परमपुरुषमुपैति दिव्यम् यदक्षरं वेदविदो वदन्ति ये विशन्ति दत्तयो वीतरागः यदच्छन्तो ब्रह्मचर्यं चरन्ति तत्ते पदं संग्रहेण प्रवृच्छे सर्वद्वाराणि संयम्य
मनोहृदि निरुध्य च मूर्धयान्याय मूर्धन्याय ध्यात्मनः प्राणमास्तुतो योगधारणम् ओमित्येकाक्षरं ब्रह्म व्याहरन् मामनुस्मरन् या प्रयाति त्यजन् देहं स याति परमां गतिम् अनन्यचेतः सततं यो मां स्मरति नित्यशः तस्याहं सुलभः पार्थ नित्ययुक्तस्य योगिनः मामुपैति पुनर्जन्म दोखालयं शाश्वतं नाप्नुवन्ति महात्मना संसिद्धिं परमां गतः आब्रह्मभुवनलोकः पुनरावर्तिनो अर्जुन मामुपैति तु कौन्तेय पुनर्जन्म न विद्यते सहस्रयुगपर्यन्त महर्यद ब्रह्मणो विदो रात्रिं युगसहस्रान्तां ते होरात्रिविदो जना अव्यक्तादव्यक्तयः सर्वः प्रभवन्ति हरागमे रात्रयागमे प्रलीयन्ते तत्रैवाव्यक्तसंज्ञके भूतिग्रामः सैवायं भूत्वा भूत्वा प्रलीयते रात्रयागमे वशः पार्थ प्रभवते हरागमे परस्तस्मातु भावोऽन्यो व्यक्तो व्यक्ताति सनातनः यास सर्वेषु भूतेषु नश्यस्तु न विनश्यते अव्यक्तोऽक्षर इत्युक्तस्तमाहु परमां गतिं यं प्राप्य न निवर्तन्ते तद्धाम परमं मम पुरुषा सा परा पार्थ भक्त्या लभस्य तुनन्नया यस्शान्तः स्थानि भूतानि येन सर्वमिदं ततम् यत्र काले त्वनावृत्य मा वृत्तिं चैव योगिनः प्रयाता यान्ति तं कालं वक्ष्यामि भरतर्षभ अग्निर्ज्योतिः सह सुखला षण्मासा उत्तरायणं तत्र प्रयाता गच्छन्त्य ब्रह्मविदो जनः धूमो रात्रस्तथा कृष्णः षण्मासा दक्षिणायनं तत्र चान्द्रमसं ज्योतिर्योगी प्राप्य निवर्तते शुक्लकृष्णे गतीयेते जगता शाश्वते मते एकया याति नावृत्य मन्यायः वर्तते पुनः नयते श्रुते पार्थ जानन् योगी मुह्यति कश्चन तस्मात् सर्वेषु कालेषु योगयुक्तो भवार्जुन वेदेषु यज्ञेषु तपःसु चैव दानेषु यत् पुण्यफलं प्रदिष्टम् अत्येति तत् सर्वमिदं विदित्वा योगी परं स्थानमुपैति चाद्यम् ओम तस्य श्रीमद्भगवद्गीतासु उपनिषद ब्रह्म विद्यायां योग शास्त्रे श्री कृष्णार्जुन संवादे अक्षर ब्रह्म योगो नामाष्टमो अध्याय। हरि ओम तत्सत् हरि ओम तत्सत् हरि ओम तत्सत्। ओम श्री परमात्मने नमः। अथ नवमोऽध्यायः। श्री भगवानुवाच इदं तु ते गुह्यतमं प्रवक्ष्याम्यनुसूयवे ज्ञानं विज्ञानसहितं यज्ञात्वा मोक्षसे शुभात्। राजविद्या राजगुह्यं पवित्रमिदमुत्तमं प्रत्यक्षावगमं धर्म्यं सुसुखं कर्तुमव्ययम्। अश्रद्धधानः पुरुषः धर्मस्यास्य परन्तपः अप्राप्य मां निवर्तन्ते मृत्युसंसारवर्तमनि। मया तत्मिदं सर्वं जगद्व्यक्तमूर्तनः मतिस्थानि सर्वभूतानि न चाहं तेषु व्यवस्थितः न च मतिस्थानि भूतानि। पश्य मे योगमैश्वरं भूतघ्न च भूतस्थो ममात्मा भूतभावनः। यथाकाशे स्थितो नित्यं वायु सर्वत्र गो महान् तथा सर्वाणि भूतानि मतिस्थानीत्युपधारय। सर्वभूतानि कौन्तेय प्रकृतिं यान्ति मामिकां कल्पक्षय पुनस्तानि कल्पादौ विसृजामहम्।
प्रकृतिं स्वामुपष्टाभ्य विसृजामि पुनः पुनः भूतग्राममिमं कृष्णमवशं प्रकृतेर्वशात् न च मां तानि कर्माणि निवेदयन्ति धनञ्जय उदासीनि वदासीन मसक्तं तेषु कर्मसु मयाध्यक्षेण प्रकृतिः सूयते चराचरं हेतूनानेन कौन्तेय जगद्विपरिवर्तते अवजानन्ति मां मूढः मानुषीं तनुमाश्रितं परमभावं जानन्तो मम भूतमहेश्वरं मोहासा मोघकर्माणो मोघज्ञानाविचेतसः राक्षसी मासुरीं चैव प्रकृतिं मोहनीं श्रुतः महात्मानस्तु मां पार्थ दैवीं प्रकृतिमाश्रितः वजन्ति नन्यमनसो ज्ञात्वा भूतादिमव्ययं सततं कीर्तयन्तो मां यतन्तस्य दृढव्रतः नमस्यन्तस्य मां भक्त्या नित्ययुक्ता उपासते ज्ञाने यज्ञेन चापन्ने यजन्तो मामुपासते एकत्वेन पृथक्त्वेन बहुधा विश्वतो मुखम् अहं क्रतुरहं यज्ञः सुधाहमहम् औषधं मन्त्रोऽहमहमेवाज्यमहं नगिनिरहं हुतं पिताहमस्य जगतो माता दाता पितामह वेद्यं पवित्रमोङ्कार ऋक्षामि यजुरेव च गतिर्भर्तः प्राभु साक्षी निवासा शरणं सुहृत् प्रभवा प्रलयः स्थानं निधानं बीजमव्ययं तपाम्यहमहं वर्षं निगृह्णामृत्युसृजामि च अमर्तं चैव मृत्युश्च सदसच्चाहमर्जुनः त्रिविद्या मां सोमपापूतपापः यज्ञैरिष्ट्वा सुकृतं प्रार्थयन्ते ते पुण्यमासाद्य सुरेन्द्रलोकमसनन्ति दिव्यान् दिविदेव भोगान् ते तं भुक्त्वा स्वर्गलोकं विशालं क्षीणे पुण्ये मर्त्यलोकं विशन्ति एवं त्रैधर्ममनुप्रपन्ना गतागतं कामकामा लभन्ते अनन्याश्चिन्तयन्तो मां ये जना पर्युपासते तेषां नित्यभियुक्तानां योगक्षेमं वहामयम् ये अप्यन्य देवता भक्ता यजन्ते श्रद्धयान्विता ते अपि मामेव कौन्तेय यजन्ति विधिपूर्वकम् अहं हि सर्वयज्ञानां भोक्ता च प्रभुरेव च न तु मामभिजानन्ति तत्त्वेनातिश्च्यवन्ति ते यान्ति देवव्रतः देवानि पितॄन् यान्ति पितृव्रतः भूतानि यान्ति भूतेज्यः यान्ति मद्याजिनोऽपि मां पत्रं पुष्पं फलं तोयं यो मे भक्त्या प्रयच्छति तदहं भक्त्युपहर्त मशनां प्रेतात्मनः यत् करोषि यदश्नासि यज्जुहोषि ददासि यत् तपस्यसि कौन्तेय तत् कुरुष्व मदर्पणं शुभाशुभफलैरेवं मोक्षसे कर्मबन्धनैः संन्यासयोगयुक्तात्मा विमुक्तो मामुपैस्यसि समोऽहं सर्वभूतेषु न मे द्वेषोऽस्ति न प्रिया ये भजन्ति तु मां भक्त्या मयि तेषु चाप्यहम् अपि चेत् सुदुराचारो भजते मामनन्यभाक् साधुरेव समन्तव्यः सम्यग् व्यवस्थितो हि स क्षिप्रं भवति धर्मात्मा शाश्वतशान्तिं निगच्छते कौन्तेय प्रतिजानीह न मे भक्ता प्रणश्यते मां हि पार्थ विपाश्रित्य ये अपि स्युः पापयोनयः स्त्रियो वैश्य तथा शूद्रास्ते अपि यान्ति परां गतिं किं पुनर्ब्रह्मणा पुण्यः भक्ता राजऋषयस्तथा अनित्यं सुखं लोकमिमं प्राप्य भजस्व मां मन्मना भव मद्भक्तो मध्याजी मां नमस्कुरु मामे वैश्यस्य युक्तोऽयैव महात्मानं मत्परायणः ओम तस्य श्रीमद्भगवद्गीता उपनिषद्ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे राजविद्या राजगुह्य योगो नाम नवमोऽध्यायः। हरि ओम तत्सत् हरि ओम तत्सत् हरि ओम तत्सत्। श्री राधा कृष्ण कमलेभ्यो अर्पितमस्तु। जय राधा राधा जय राधा जय श्री राधा। जय कृष्णा कृष्णा जय कृष्णा जय श्री कृष्ण।